मही धर्म प्रोचित कैतवोत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रव संयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। ओम श्रीमात्रे नमः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम everybody. We are doing Bhagavata Saptaham Yajna. This morning we did the Mahatmyam, Bhagavata Mahatmyam, and entered